ओम गणेशाय नमः। शास्त्रों के अनुसार जो व्यक्ति माता दुर्गा के रूप मंत्रों को किसी अच्छे कार्य के लिए जागृत करना चाहता है, उसे सबसे पहले दुर्गा सप्तशती को शाप मुक्त करना पड़ता है। दुर्गा सप्तशती को शाप मुक्त करने के लिए सर्वप्रथम नीचे दिए गए मंत्र का 7 बार पाठ करना चाहिए। ओम ह्रीं क्लीं श्रीं क्रांक्री चंडिका दैव्ये शापनाशानुग्रहम कुरु कुरु स्वाहा। इस मंत्र का उच्चारण करने के बाद नीचे दिए गए मंत्र का उच्चारण 21 बार करना चाहिए। ओम श्रीं क्लीं ह्रीं सप्तशती चंडिके उत्कीर्णम कुरु कुरु स्वाहा। इसके बाद नीचे दिए गए मंत्र का जाप 21 बार करना चाहिए। ओम ह्रीं ह्रीं वम वम एम एम मृत संजीवनी विधे मृत्युम थापे तथापे क्रीं ह्रीं ह्रीं वम स्वाहा। अंत में निम्नलिखित मंत्र का 108 बार जाप करना होता है। ओम श्रीं श्रीं क्लीं हूं ओम ऐं क्षोभे मोहे उत्कीले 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 ठम ठम। ओम श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। विनियोगः। ओम प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदः स्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः। अथ ध्यानम्। खड्गम् चक्रदेशु चाप परिघान् शूलम् भशुण्डी शिरः शङ्खम् सन्दधतीम् क्रयस्त्रीनयनाम् सर्वाङ्गभूषावृताम् नीलाशम् द्युतिमास्य पाददशकाम् सेवे महाकालिकाम् इयामस्तौत्स्वपिते हरौ कमलजौ हन्तुम् मधुम् कैटभम्। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथ्यते अष्टमः निशामे तदुत्पत्तिम् विस्तराद् गदतोमम् महामायानुभावेन यथा मनन्त्राधिपः स बभूव महाभागः सावर्णिस्तन्योरभे। स्वारोचिषे अन्तरे पूर्वम् चैत्रवंशमुद्भवा सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पाल्यतः सम्यक् प्रजः पुत्राणि वौरसान् बभूवु शत्रवो भूपा कोलाभिध्वंसनस्तदा तस्य तैर्भवत् युद्धमति प्रबल दण्डिनः न्यूनैरपि सतैर्युद्धे कोलाभिध्वंसभिर्जितः ततः स्वपरमायातो निजदेशाधिपो अभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः केशो बलम् चापहृतम् तत्रापि स्वपुरे ततः ततो मृगया व्याजेन स्वाम्यः स भूपतिः एकाकी है मारुह्य जगाम गहनम् वनम् सा तत्राश्रम मद्राक्षीर् द्विजवरस्य मेधसः प्रशान्तश्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्यौ कश्चित् सकालम् च मुनिना तेन सत्कृतः इतश्चेतश्विचरन् तस्मिन् मुनिवराश्रमे सो अचिन्त्यत् तदा तत्र ममात्वा कृष्टचेतनः मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरोम् हि तत् मद्भृत्यैस्तैर्सद्भृत्यैः धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरी वशम् यातः कान् भोगानुप्लपस्यते ये ममानुगता नित्यम् प्रसाद धन भोजनैः अनुवृत्तिम् ध्रुवम् ते अद्य कुर्वन्त्यन्यमिहिमिताम् असम्यग् व्ययशीलैस्तैः कुर्वद्भिः सततम् व्ययम् सञ्चितः स्वति दुःखेन क्षयम् केशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राशमाभ्यासे वैश्मेकम् ददर्शसः श्रापृष्टस्तेन कस्त्वम् वो हेतुश्चागमनयत्र कः सशोक इव कस्मात्त्वम् दुर्मना इव लक्ष्यसे इत्याकरण वचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवास तम् वैश्यः प्रश्रयावनतो नृपम्।
वैश्योवाच समाधिर्नाम वैश्यो अहम उत्पन्नो धनिनाम कुले पुत्रदारैर्निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनर्दारैः पुत्रैरादाय मे धनम् वनम् अभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सो अहम् न वेद्मि पुत्राणाम् कुशलातमिकाम् प्रभृतिम् स्वजनानाम् च दाराणाम् चात्र संस्थिताः किम् नु तेषाम् गृहे क्षेममक्षेमम् किम् नु साम्प्रतम् कथम् ते किम् नु सद्वृता दुर्वृतः किम् नु मे सुतः राजा उवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किम् भवता स्नेहम् अनुबध्नाति मानसम् वैश्योवाच एमेतद् यथा प्राह भवानस्मद्गतम् वचः किम् करोमि न बध्नाति मम निःश्रुताम् मनः यैः सन्त्यज्य पितृ स्नेहम् धनलुब्धैर्निराकृतः पतिस्वजनहार्दम् च हार्दि तेषवेव मे मनः किम् मे तन्नाभिजानामि जानन्नपि महामते यत् प्रेम प्रवणम् चित्तम् विगुणेष्वपि बन्धुषु तेषाम् कृते मे निःश्वासो दौर्मनस्यम् च जायते करोमि किम् यन् मनस्तेष्व प्रीतिषु निष्ठुरम् मार्कण्डेयोवाच ततस्तौ सहितो विप्र तम् मुनि समुपस्थितौ समाधिर्नाम् वैश्यो असौ स च पार्थिवसत्तमः कृत्वा तु तौ यथा न्यायम् यथार्हम् तेन संविदम् उविष्टौ कथा काच्चिच्चक्रतुर्वैरश्व पार्थिवौ राजोवाच भगवन्स्त्वामहम् इष्टुमिच्छामेकम् वदस्व तत् दुःखाय यन्मे मनसा स्वचित्ताय तताम् विना मम त्वम् गतराजस्य राजङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किम् तेन मुनिसत्तमम् अयम् च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्जितः स्वजनेन च सन्त्यक्तेषु हार्दी तथाप्यति एवमेस्तथाहम् च द्वावप्यत्यन्त दुःखितौ दृष्टिदोषे अपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्त्रोर्विषयगोचरे विषयास्तमहाभाग याति चैवम् पृथक् पृथक् दिवान्धा प्राणिनः केचित् रात्राबन्धा तथा परे केचित् दिवा तथा रात्रौ प्राणिनास्तुल्यदृष्ट्यः ज्ञानिनो मनुजः सत्यम् किन्तु तेनाहि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानम् च तन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम् मनुष्याणाम् यत्तेषाम् तुल्यमन्यत्तथोभयो ज्ञाने अपि सति पश्यैतान् पतङ्गाच्छावचञ्चुषु कण्मोक्षाद्धृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुव्याघ्र साभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वितान् किन्न पश्यति तथापि ममता वर्ते मोहगर्ते निपातितः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयाकार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैक्षा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सः बालादकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वम् जगदेच्चराचरम् सैषा प्रसन्नता वरदा नृणाम् भवति मुक्तये स विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धे हेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति याम् भवान् ब्रवीति कथम् उत्पन्ना सा कर्मा यश्च किम् द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वम् श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदम् ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयताम् मम देवानाम् कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्यापविधीयते योगनिद्राम् यदा विष्णुर्जगत्येकारणीकृते आस्ति शेषमभिजत् कल्पान्ते भगवान् प्रभु तदा द्वावसरौ घोरौ विख्यातौ मधुकैटवौ विष्णुकर्णमलोद्भूतौ हन्तुम् ब्रह्माण्मुद्यतौ सनाभिकमले विष्णुः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा त्वाप्सुरौ चौग्रौ प्रसुप्तम् च जनार्दनम् तुष्टाव्योगनिद्राणाम्
तामेकाग्रहृदय स्थितः विबोधनार्थाय हरेर्हरिनेत्र कृतालयाम् विन्ध्येश्वरीं जगद्धात्रीं स्थिति संहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभु। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वष्टकारा सुरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थितः अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषितः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा स्मृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वां श्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी वाणभशुण्डी परिगायुधा सौम्या सौम्यत्राशेष सौम्येभ्यस्त्वति सुन्दरी परा प्राणां परमां त्वमेव परमेश्वरी यत्किञ्चित् क्वचिदस्तु सत्सद्वाखिलात्मिके तस्य सर्वस्य या शक्तिस्ता त्वं किं सतूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशं नीता कस्त्वां स्तोतुमिहेश्वरः विष्णुः श्रीर्ग्रहणम् अहमीशानेव च कारितास्ते यतो अतस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्दैवी संस्तुता मोहयैतो दुराधर्षावसरो मधुकैटवौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियातामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटवौ नेत्रास्य नासिका बाहु हृद्येभ्यस्तथो रसः निर्गम्य दर्शने तस्यौ ब्रह्मणो अव्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकारणवे अहिष्यन्ना ततः सा ददृशै च तौ मधुकैटभौ दुरात्मानाम् अतिवीरपराक्रमौ क्रोधरक्ते क्षणाबन्तुम् ब्रह्माणम् जनितोद्यमौ समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः ताभ्यप्यति ब्लोन्मत्तौ महामाया विमोहितौ उक्तवन्तो वरोस्मत्तौ त्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम बध्यावुभावपि किमन्येन वरेणात्र एतावद्धीवृत्तम् मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयम् जगत् विलोकिताभ्यां गदितो भगवान् कमलेक्षणः आवां जहि न यत्रोर्वि सलिलेन परिप्लुता ऋषिरुवाच तथैत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्नेन जघने शिरसीतयोः एमेषा समुत्पन्ना ब्रह्मणा संस्तुतास्त्वयम् प्रभामस्या देवास्तु भूया शृणु वदामि ते ऐं ओम् इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये मधुकैटवधो नाम प्रथमोऽध्यायः। ॐ श्री दुर्गायै नमः। अथ द्वितीयोऽध्यायः। विनियोगः। ॐ मध्यम चरित्रस्य विष्णुर्षिर्महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजम् वायुस्तत्त्वं यजुर्वेदः स्वरूपम् श्रीमहालक्ष्मी प्रीत्यर्थम् मध्यम चरित्र जपे विनियोगः। अथ ध्यानम्। ॐ अक्षिक्सक्पर्शुं गदेषु कुशलम् पद्मम् धनुषकुण्डिकाम् दण्डम् शक्तिमसिम् च चरम् जलजम् घण्टाम् सुराभाजनम् शूलम् पाशुदर्शने च दधतीम् हस्तैः प्रसन्नाननाम्
सेवे सैर्भमर्दिनीं हि महालक्ष्मी सरोजस्थिताम्। ॐ हरिं ऋषिरुवाच देवासुरमभूद्युद्धम् पूर्वमब्शतं पुरा महिषे असुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो अभून् महिषासुरः ततः पराजिता देवः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृतं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशः कथ्यामासुर देवाभिभवविस्तरम् सुरेन्द्रागण्यनिलेन्दूनां यमस्य वर्णस्य च ऐलेषां चाधिकारां सा स्वमेवाधितिष्ठति स्वर्गान् निराकृतः सर्वे तेन देवगणा भुवि विचरन्ति यथा मृत्या महिषेण दुरात्मना एतद्वदः कथितं सर्वममरारि विचेषितं शरणं वः प्रपन्ना स्मो वधस्तस्य विचिन्तयताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रकुटीकुटिलाननौः ततो अतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्रां महत्तेजो ब्रह्मणा शङ्करस्य च अयनेषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैकं समगच्छत् अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं दद्रश्युस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तद्भून्नारी व्याप्तलोकत्रयं तुषा यदभूच्छाम्बभं तेजस्तेनाजायत्तन्मुखम् याम्येन चाभवन् केशा बाहवो विष्णुतेजसः सौम्येन स्तनयोर्युग्मम् मध्यं चैन्द्रेण चाबभत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्य तेजसा पादौ तदुङ्गुल्योऽर्कतेजसः वसूनां चक्राङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्तः सम्भूतः प्रजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावक तेजसा भ्रुवौ च सन्ध्योस्तेजः श्रवणावनलस्य च अयनेषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशि समुद्भवां तां विलोकमुदं प्रापुर्मरामहेशार्दितः शूलं शूलाद्विष्निष्कृष्य ददौ तस्यै पिनाद्धिक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशाद्मराधिपः ददौ तस्यै सहस्राक्षो घण्टमैरावताद्गजात् कालदण्डाद्युमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्चरं च निर्मलम् क्षीरोदश्चामलम् हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रम् तथा शुभ्रम् केयूरान् सरबाहुषु नूपरौ विमलौ तद्वद् ग्रैव्यक्मनुत्तमम् अङ्गुलीयकृत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अमलान् पङ्कजां मालां शीर्षयूरसी चापराम् अदद्धजलधिस्तस्यै पङ्कजं चातिशोभितम् हिमवानवाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सूर्या पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणि विभूषितम् नागहारं ददौ तस्यै धत्ते यः पृथ्वीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानितः ननाद्विच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नम् आपूरितं नभः अमायतातिमहता प्रतिशब्दो महानुभूत् चक्षुभुः सकलालोकः समुद्राश्च कम्पिरे चचाल वसुधा चेलुः सकलाश्च महीधरः जयति देवाश्च मुदा तामुच्चुः सिंहवाहिनी तुष्टुवुर्मन्नश्चैनां भक्ति नम्रतात्मूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नदाखिल सैन्यास्ते सुमुत्तुस्थुरुदायुधः
अह किमेदिति क्रोधादाभाष्य महिषासुर अभ्यधावत् तं शब्दम् अशेषैर्सुरैर्वृतः सा ददर्श ततो देवीम् व्याप्तलोकत्रयीम् तुषा पादाक्रान्त्या नतभुवम् किरीटोल्लिखिताम्बराम् क्षोभिताशेषपातालाम् धनुर्जा निःस्वनेन ताम् दिशो भुज सहस्रेण समन्ताद्व्याप्य संस्थाम् ततः प्रवृत्ते युद्धम् तया देव्या सुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपित दिगन्तरम् महिषासुरसेनानीश्च चक्षुराक्षो महासुरः युयुधे चाम्रश्चान्यैश्चतुरङ्गबलान्वितः रथानाम् युतैः खड्गविरुद्ग्राख्यो महासुरः अयुध्यता युतानाम् च सहस्रेण महाहनुः 50 नियुतैर्शिलोमा महासुरः अयुतानाम् शतैः खड्भिर्वाष्कलो युयुधेरणे गजबाजि सहस्रौ घेरन्नैकैः परिवारितः वृतो रथानाम् कोट्या च युद्धे तस्मिन् युध्ययत् बिडालाख्यो अयुतानाम् च 50 युयुधे संयुगे तत्र रथानाम् परिवारितः अन्ये च तत्रायुत्सो रथनाग्र्यैर्वृतः युयुधु संयुगे देव्या सह तत्र महासुरः कोटिकोटिसहस्रैस्तु रथानाम् दन्तिनाम् तथा हयानाम् च वृतो युद्धे तत्रा बभून् महिषासुरः तोम्रैर्भिन्दीपालैश्च शक्तिभिर्मूसलैस्तथा युयुधु संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवीम् खड्ग प्रहारैस्तु ते ताम् हन्तुम् प्रचक्रमुः सापि देवी ततस्तानि शस्त्राणस्त्राणि चण्डिका लील्यै प्रचिच्छेद निजशस्त्रास्त्रवर्षिणि अनायस्तानना देवी स्तूयमाना सुरशिर्भिः मुमोच्चासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरि स्वपि क्रुद्धो धुत्सटो देव्या वाहनकेशरि चचारासुरसैन्येषु वनेष्विहुताशनः निःश्वासान् मुमुच्चेयांश्च युद्धमानारण्यम्बिकः ता एव सद्या सम्भूता गणः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दीपालासपट्टिशैः नाशयन्तो असुरगणान् देवी शक्त्युपबृंहितः अवादयन्त पट्हान् गणः शङ्खास्तथा परे मृदङ्गाश्च थैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान् महासुरान् पात्यामाश्चैवान्यान् घण्टास्वन् विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरम् मुसलेन भृशम् हतः केचिन्निपतिता भूमौ भिन्नः शूलेन वक्षसि निरन्तरः क्षरौघेन कृतः केचिदरणाज्रे शयेनानुकारिणः प्राणान् मुमुच्चुस्त्रीदशार्दनः केषाञ्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारितः विच्छिन्नजङ्घास्त्वपरे पेतुरव्याम् महासुरः एकवावक्षिचरणः केचिद्देव्या द्विधा कृतः छिन्नेऽपि चान्ये शिरसि पतितः पुनरुत्थितः कबन्धा युयुधुर्देव्या गृहीत परमायुधः नन्दितुश्चापरे तत्र युद्धे तुरील्याश्रितः कबन्धाश्छिन्नशीर्षा खड्गशक्तिवृष्टिपाण्यः तिष्ठेति भाषन्तो देवी मन्ये महासुरः पातितै रथनागाश्वैर्सुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत स्महारणः शोणितौधा महानद्या सद्यस्तत्र प्रसुश्रुभु मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यम् असुराणाम् तथाम्बिका निन्येक्षयम् तथा वह्निस्तृणदारुमहाचयम् सा च सिंहो महानादम् उत्सृजन् धुत्केशरः शरीरेभ्यो मरारेणामसूनिव विचन्वति देव्या गणैश्च तैस्तत्र कृतम् युद्धम् महासुरैः यथैषाम् तुतुषुर्देवः पुष्पवृष्टिमुचो दिवि ओम् इति श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुर सैन्यवधो नाम द्वितीयो अध्यायः।
ॐ नमश्चण्डिकायै। अथ तृतीयोऽध्यायः। अथ ध्यानम्। ॐ उदयद्भानुसहस्रकान्तिम् अरुणक्षौमाम् शिरोमालिकाम् रक्तालिप्तपयोधराम् जपवटीम् विद्यामभीतिम् वरम् हस्ताब्जैर्धतीम् त्रिनेत्र विलसद्वक्त्रारविन्दश्रियम् देवीम् वध्यमाशुरत्मुक्ताम् वन्दे अरविन्दस्थिताम्। ॐ ऋषिरुवाच निहन्यमानम् तत्सैन्यम् अवलोक्य महासुरः सेनानीश्चुक्षरः कोपाद्ययो योधमथाम्बिकाम् स देवी शर्वर्षेण बवर्ष समरे असुरः यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयरः तस्य छित्त्वा ततो देवी लील्यैव शरोत्तरान् जघान् तुर्गान् बाणैर्यन्तारम् चैव वाजिनाम् चिच्छेद च धुना सद्यो ध्वजम् तात समुच्छ्रितम् बिभ्याच्चैत्रगात्रेषु छिन्धन्वानुमाशुगैः सच्छिन्धन्वा विरथो हताश्चो हत्सारथिः अभ्यधावत्ताम् देवी खड्गचर्मधरोऽसुरा सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान् भुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजम् प्राप्य पफाल नृपनन्दन ततो जग्राह शूलम् स कोपादरुणलोचनः विक्षेप्य ततस्तत्तु भद्रकाल्या महासुरः जाज्वल्यमानम् तेजोभिः रविबिम्बम् इमाम्बरात् दृष्ट्वा तदापच्छूलम् देवी झूलम् अमुञ्चत् तच्छूलम् श्रद्धा तेन नीतम् स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम् गजारूढश्चाम्रस्त्री दशार्दनः सोऽपि शक्तिम् ममोचात् देव्यास्ताम्बिकादुतम् हुङ्काराभ्यताम् भूमौ पातयामास निष्प्रभाम् भग्नाम् शक्तिम् निपतिताम् दृष्ट्वा क्रोधसमन्वितः चिक्षेप चाम्रः शूलम् बाणैस्तदपि साच्छिन्नत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः वायुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारणः युद्धयामानो ततौ स्तुतु तस्मान्नागान् महीगतौ युयुधाते अति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिण करप्रहारेण शिरश्चाम्रस्य पृथक्कृतम् उदग्रश्च रणे देव्यः शिलावृक्षाद्विरहितः दन्तमुष्टिस्थलश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोधतम् बाष्कलम् भिन्दिपालेन बाणैस्ताम्रम् तथान्धकम् उग्रास्समुग्रवीरम् च तथैव च महाहनुम् त्रिनेत्राज त्रिशूलेन जघान परमेश्वरी बिडालस्यासिनाकायात् पातयामास वैशिरः दुर्धरम् दुर्मुखम् चौभौ शरैर्निन्ये यमक्षयम् एवम् संक्षीयमाणे तु स्वसैन्ये महिषासुरा माहिषेण स्वरूपेण त्रास्यामास्तान् गणान् कांशिचत्तुण्ड प्रहारेण पुरक्षेपैस्तथापरान् लाङ्गूलताण्डितांश्चान्यात् शृङ्गाभ्याम् च विदारितान् वेगेन कांश्चित्परान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकम् अभ्यधावत् सोऽसुरः सिंहम् हन्तुम् महादेव्यः कोपम् चक्रे ततोऽम्बिकः सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्याम् पर्वतान्चाञ्चिक्षेण च ननाद च वेगभ्रमण विक्षुण्णा मही तस्य वशीर्यत् लाङ्गूलेनाहतश्चाभि प्लावयामास सर्वतः धुत्शृङ्गभिन्नाश्च खण्डम् खण्डम् युयुर्धनः श्वासानिलास्तः शत्सो निपेतुर्नभसोऽचलः इति क्रोधसमाधमात् मापतन्तम् महासुरम् दृष्ट्वा सा चण्डिका कोपम् तद्वधाय तदाकरोत् साक्षिपित्वा तस्य वै पाशम् तम्बवन्द महासुरम् तत्याज्माहिषम् रूपम् स्वपि बद्धो महामृधे तथा सिंहो अभवत् सद्यो यावत् तस्याम्बिका शिरः
छिन्नति तावत् पुरुषा खड्गपाणिर् दर्शयत् तत् एवाशु पुरुषम् देवी चिच्छेद सायकैः तम् खड्गचर्मणा सार्धम् तथा सो अनुभून् महागजः करेण च महासिंहम् तम् च कर्षजगर्ज च कर्षतस्तु करम् देवी खड्गेन निर्कृन्तत् ततो महासुरो भूयो माहिषम् वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यम् सचराचरम् ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमम् पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्मदोधतः विषाणाभ्याम् च चिक्षेप चण्डिकाम् प्रति भूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तम् मधोद्धूत मुखरागाकुलाक्षरम् देव्योवाच गरज गरज क्षणम् मूढ मधु यावत् पिबाम्यहम् मया त्वयि हते यत्रैव गर्जिष्यन्त्याशु देवता ऋषिरुवाच हे मुक्त्वा समुत्पत्य सा अरूढा तु महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैन्मताडयत् ततः सोऽपि पदा आक्रान् तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीद् देवया वीर्येण संवृता अर्धनिष्क्रान्तेवासौ युद्धमानो महासुरा तया महासिना देव्या शिरिच्छित्वा निपातितः ततो हा कृतम् सर्वम् दैत्यसैन्यम् न नाशतत् प्रहर्षम् च परम् जग्सुः सकला देवतागणः तुष्टुवुस्ताम् सुराम् देवीम् सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपत्यो नन्दितुश्चाप्सरो गणः इति श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। ओम नमश्चण्डिकायै। अथ चतुर्थोऽध्यायः। अथ ध्यानम्। ओम कालाभ्राभाम् कटाक्षैररिकुलभेदाम् मौलिबद्धेन्दुरेखाम् शङ्खम् चक्रम् कृपाणम् त्रिशिखमपि करैरुद्भन्ति त्रिनेत्राम् सिंहस्कन्धाधिरूढाम् त्रिभुवनमखिलम् तेजसा पूरयन्तीम् ध्याये दुर्गाम् जयाख्याम् त्रिदश परिवृताम् सेविताम् सिद्धिकामैः। ओम ऋषिरुवाच शक्राद्यः सुरगुणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्यः ताम् तुष्टुवुः प्रणति निमृशरोधरान् सा वागभिः प्रहर्ष पुलकोद्गम् चारुदेहः देव्या यया तत्मिदम् जगदात्मशक्त्या निःशेष देवगण शक्ति सम्मूहमूर्त्या ताम्बिकामखिल देव महर्षि पूज्याम् भक्त्या नतः सं विदधातु शुभानि सानः यस्याः प्रभावम् अतुलम् भगवानन्तो ब्रह्मा हरश्च नाहि वक्तुमलम् बलम् च सा चण्डिका अखिल जगत् परिपालनाय नाशाय चाशुभयस्य मतिम् करोतु। या श्री स्वयं सुकृतिना भवनेषु लक्ष्मीः पापात्मना कृद्भ्याम् हृदयेषु बुद्धिः श्रद्धा सताम् कुल जनप्रभवस्य लज्जाम् ताम् त्वाम् नतासम् परिपालय देवि विश्वम्। किम् वर्ण्याम् तत् रूपमचिन्तमेतत् किम् चाति वीरमसुरक्षयकारि भूरि किम् चाहवेषु चरितानि त्वाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्त जगताम् त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिर्व्यापारः सर्वाश्रयाखिलमिदम् जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्यः यस्याः समस्त सुरता समुदीर्णेन तृप्तिम् प्याति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत्येव जनैः स्वधाच या मुक्ति हेतुर्विचिन्त्य महाव्रता त्वम् अभ्यसे सुनियतेन्द्रिय तत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्जुषाम् निधानम् उद्गीत रम्यपाद पाठवताम् च साम्नाम् देवी त्रयी भगवती भवभावनाय वारत्ता च सर्वजगताम् परमार्तिहन्त्री मेधासि देवी विदिताखिल शास्त्रसारा दुर्गासि दुर्भवसागरनौरसङ्गः श्रीः कैटभारि हृदये कृताधिवासा गौरी त्वमेव शशिमौलिकृत प्रतिष्ठा
ईशत् सहासं मलं परिपूर्ण चंद्रा बिंबानुकारी कनकोत्तम कांति कांतम अत्यद्भुतम प्रहृत मातुरुषा तथापि वक्त्रम विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुप्तम भ्रकुटीकरालम उद्यच्छ शांक सदृश छवीयन्य सद्यः प्राणान् मुमोच महिषस्तदैव चित्रम कैर्जीव्यते हि कुप्तान्ताकर्षणेन देवी प्रसीद परमा भवती भवाये सद्यो विनाशयसि कोवती कुलानि विज्ञातमेतद्धुनैव यदस्तमेदन् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसिना च सीदति धर्मवर्गः धन्यास्तेव निभृतात्मभृत्यदारा येषां सदा अभ्युदयदा भवति प्रसन्ना धर्म्याणि देवी सकलानि सदैव कर्माणि यत्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवी तेन दुर्गे स्मृता हर्षि भीतिमशेष जन्तोः सुस्तैः स्मिता मतिमतीव शुभान् ददासि दारिद्र्य दुख भय हारिणी कातुदन्या सर्वोपकार करणाय सदा अर्द्रिचित्तः एभिर्हितैर्जगदुपैति सुखं तथैति कुर्वन्तु नाम नरकाय चिराय पापम् संग्राम मृत्युम् अधिगम्य दिव्यं प्रयान्तु मत्वेति नून महितान् विनहंसि देवी दिष्ट्वैव किन्न भवति प्रकृति भस्म सर्वासुरान्रेषु यत् प्रहृणोषि शस्त्रम् लोकान् प्रयान्तु रिभोऽपि शस्त्रपूता इत्थं सतिर्भवति तेष्वपि तेत्साध्वी खड्ग प्रभानिक्र विस्फोरणैस्तथोग्रैः शूलाग्रकान्ति निभेन्द्रिशोऽसुराणाम् यन्नागताम् विलयमंशुम् यदिन्दुखण्डम् योग्याननम् तद्विलोकयताम् तदेतत् दुर्वृत्तवृत्शमनम् तव देवी शीलम् रूपम् तथैव चिन्त्यमतुल्यमन्यैः वीर्यम् च हन्त्री हृदेव प्राक्रमाणाम् वैरिष्वपि प्रकृतैव दया त्वेत्थम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपम् च शत्रुभय कारित्यहारि कुत्र चित्ते कृपा समनिष्ठा त्रिदृष्टा तयैव देवी वर्धे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन प्रातम् त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवम् रिपुगुणाभयमप्यास्तम् अस्माकम् उन्मत्सुरारिभवम् नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन न पाहि चापज्ञानी स्वनेन च प्राच्याम् रक्ष प्रतीच्याम् च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्म शूलस्य उत्तरस्याम् तथेश्वरि सौम्यानाम् यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थ घोराणि तै रक्षांस्मास्तथा भुवम् खड्गशूल गदादीनि यानि चास्त्राणि ते अम्बिके करपल्लव संगीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुता स्वैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगताम् धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैः स्त्रीदशैर्दिव्यैः धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्योवाच ब्रियताम् तदशा सर्वे यदस्मोत्तो अभिवाञ्छितम् देवाऊचुः भगवत्या कृतम् सर्वम् न किञ्चिदवशिष्यते यद्यम् निहतः शत्रुस्माकम् महिषासुरः यदि चापम् बलो देयस् त्वयास्मकम् महेश्वरि संस्मृता त्वम् नो हिंसेथा प्रमापदः यश्च मृत्यः स्त्वैवेर्भिस्त्वाम् स्तोष्यत्तमलानने तस्य वित्यर्धविभवैर्धनदारादिसम्पदाम् वृद्धेऽस्मत्प्रसन्नाम् त्वम् भवेथा सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतो अर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली भुवान् तर्हिता नृप इत्येतत् कथितम् भूप सम्भूता स यथा पुरा देवी देव शरीरेभ्यो जगत्त्रयहितैषिणीः पुण्यश्च गौरी देहात्सा समुद्भूता यथा भवत् बधाय दुष्टदैत्यानाम् तथा शुम्भ निशुम्भयोः रक्षणाय च लोकानाम् देवानामुपकारिणि तच्छृणुष्व महाख्यातम् यथावत् कथयामि ते ह्रीं ओम् इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शक्रादिस्तुतिर्नाम चतुर्थो अध्यायः। ओम नमश्चण्डिकायै
अथ पंचमोऽध्यायः विनियोगः। ओम अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवतः अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजम् सूर्यस्तत्त्वम् सामवेदः स्वरूपम् महासरस्वती प्रीति अर्थे उत्तरचरित्र पाठे विनियोगः। अथ ध्यानम्। ओम घंटा शूलहलानि शंखमुसले चक्रम् धनुसायकम् हस्ताब्जैर्धतीम् धनान्तविलसच्छीम् तांशुतुल्य प्रभावम् गौरी देशमुद्भवाम् त्रिजगतामाधारभूताम् महा पूर्वामत्र सरस्वतीमनुभजे शुभादिदैत्यार्दिनी। ओम कलीम् ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् सुराभ्याम् शचीपतेः त्रैलोक्यम् यज्ञभागाश्च हृता मद्बलाश्रयात् तावेव सूर्यताम् तद्वद् अधिकारम् तथैवरम् कौबेर्मथ्याम्यम् च चक्राते वरुणस्य च तावेव पवनर्धिम् च चक्रतुर्वहनि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्यः पराजितः हृताधिकारस्त्री दशास्ताभ्याम् सर्वे निराकृतः महासुराभ्याम् ताम् देवीम् संसमृत्य पराजिताम् त्यासमाकम् बलो दत्तो यथा अपत्सु स्मृताखिलः भवताम् नाश्यष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिर्देवा हिमवन्तम् नगेश्वरम् जग्मुस्तत्र ततो देवीम् विष्णुमायाम् प्रतुष्टुवुः। देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै नियतः प्रणतः समताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्रूपिण्यै सुखायै सततम् नमः कल्याण्यै प्रणताम् वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृताम् लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततम् नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतने विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
लक्ष्मीरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सत्तं तस्यै व्याप्तिदेव्यै नमो नमः। चित्तरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्री शुभानि भद्राण्यभिहन्तु चाप्दः। या साम्प्रतम् चोधत् दैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते। या च स्मृता तदक्षणमेव हन्ति नः सर्वापदो भक्तिविनिम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानाम् देवानाम् तत्र पार्वती स्नातुमभ्याययौ तोये जाह्नव्या नृपनन्दन। साब्रवीतान् सुरान् शुभ्रूर्भवदिभिः स्तुवते यत्र कः शरीरकोशतश्चास्यः समुद्भूता ब्रवीच्यवः। स्तोत्रम् ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिकाः कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्याम् विनिर्गतायाम् तु कृष्णा भूत्सापि पार्वती कालकेति समाख्याता हिमाचल कृताश्रयाः। ततो अम्बिकाम् परम् रूपम् बिभ्राणाम् सुमनोहरम् ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयौ। ताभ्याम् शुम्भाय चाख्याता अतीव सुमनोहराः काप्यास्ते स्त्री महाराज भास्यन्ती हिमाचलम्। नैव तादृक् क्वचिद्रूपम् दृष्टम् केनचिदुत्तमम् जायताम् काप्यसौ देवी गृह्यताम् चासुरेश्वर। स्त्रीरत्नमति चारवङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र ताम् भवान् दृष्टुमर्हति। यानि रत्नानि मणियो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतम् भान्ति ते गृहे। ऐरावतः समानीतो गजरत्नम् पुरन्दरात् पारिजाततरुश्चायम् तथैवोच्चैश्रवाहया। विमानम् हंससंयुक्तम् एतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतम् यदासीद्वेधसोऽद्भुतम्। निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीम् ददौ चाब्धिर्मालाम् मलानपङ्कजाम्। छत्रम् ते वारुणम् गेहे काञ्चन श्रावी तिष्ठति तथायम् स्यन्दन्वरो यः पुरा असीत् प्रजापतेः। मृत्योरुत्क्रान्तिदानाम् शक्तिरीस्त्वया हृतः पाशः सलिराजस्य भ्रातुस्त्व परिग्रहे। निशुम्भस्याब्धिजातश्च समस्ता रत्नजात्याः वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि। एवम् दैत्येन्द्ररत्नानि समस्तान्यहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयौः
प्रेषयामास सुग्रीवम् दूतम् देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनानमम् यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु सा तत्र गत्वा यत्रास्ते शैलो देशे अतिशोभिने सा देवी ताम् ततः प्राह सलक्षणम् मधुरया गिरा दूतोवाच देवी दैत्येश्वरः शुम्भस् त्रैलोके परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशमिहागता अव्याहताज्ञाः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारिः स यदः शृणुष्व तत् मम त्रैलोक्यमखिलम् मम देवावशानुगः यज्ञभागानहम् सर्वानुपाशनामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषितः तथैव गजरत्नम् च हित्वा देवेन्द्रवाहनम् क्षीरोद्मथनोद्भूतम् अश्वरत्नम् ममामरैः उच्चैः श्रवस् संज्ञम् तत् प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु ऋगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूताम् त्वाम् देवी लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् माम् वा ममानुजम् वापि निशुम्भमुरुविक्रमम् भजत्वम् चञ्चलापाङ्गी रत्नभूतासि वै यतः परमैश्वर्यम् अतुलम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्धया समालोच्य मत्परिग्रहताम् व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तः स्मिता जगौ दुर्गा भगवती भद्रा ययेदम् धार्यते जगत् देव्योवाच सत्यमुक्तम् त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किम् त्वत्र यत् प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयतामलबुद्धिः त्वात् प्रतिज्ञाया कृता पुरा यो माम् जयति सङ्ग्रामे यो मे दर्पम् व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भो अत्र निशुम्भो वा महासुरा माम् जित्वा किच्रेणात्र पाणिम् गृह्णातु मे लघु दूतवाच अवलिप्तासि मैवम् त्वम् देवी ब्रूहि ममाग्रतः त्रैलोके कः पुमांस्तिष्ठेऽग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानाम् सर्वे देवा न वै युधि तिष्ठन्ति सन्मुखे देवी किम् पुनः स्त्री त्वमेकिका इन्द्राद्यः सकला देवास्तस्थुर्येषाम् न संयुगे शुम्भादीनाम् कथाम् तेषाम् स्त्री प्रास्यसि सन्मुखम् सा त्वम् गच्छ म्यैवोक्ता पार्श्वम् शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामागमिष्यसि देव्योवाच एवमेतत् बली शुम्भो निशुम्भश्चाति वीर्यवान् किम् करोमि प्रतिज्ञा मे यदनालोचिता पुरा सा त्वम् गच्छ मयोक्तम् ते यदेतत्सर्वमादृतः तदा चक्षाव सुरेन्द्राय स च युक्तम् करोतु तत् ओम् इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या दूत संवादो नाम पंचमो अध्यायः। ओम नमश्चण्डिकायै। अथ षष्ठोऽध्यायः। अथ ध्यानम्। ओम नागाधीश्वरविष्टराम् फणिफणोत्तम सौरुरत्नावली भास्वद्देहलताम् दिवाकरनिभाम् नेत्रत्रयोद्भासिताम् माला कुंभ कपाल नीरजकराम् चन्द्रार्धचूडाम् पराम् सर्वज्ञेश्वर भैरवाङ्कनील्याम् पद्मावतीम् चिन्तये। ओम ऋषिरुवाच इत्याक्रण्य वचो देव्या
सदूतो अमर्ष पूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुरार्ततः सक्रोधः प्राह दैत्यानामधिपम् धूम्रलोचनम् हे धूम्रलोचनाशु त्वम् स्वयि सैन्यपरिवारितः तामानय बलाद्दुष्टाम् केशाकर्षण वेहबलाम् तत्परित्राणदः कश्चित् यदि वोत्तिष्ठते अपरः स हन्तव्यो अमरो वापि यक्षो गन्धर्व एव वः ऋषिरुवाच तेनाज्ञप्त सततः शीघ्रम् स दैत्यो धूम्रलोचनः वृत्तः खष्ट्या सहस्राणाम् असुराणाम् द्रुतम् ययौ सा दृष्ट्वा ताम् ततो देवीम् तुहनाचल संस्थिताम् जगादोच्चैः प्रायहीति मूलम् शुम्भ निशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्याम्येष केशाकर्षण विह्वलाम् देव्योवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्येषि मामेवम् तथा किम् ते करोम्यहम् ऋषिरुवाच इत्युक्तः सो अभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तम् भस्म सा चकाराम्बिका ततः अथ क्रुद्धम् महासैन्यमसुराणाम् तथाम्बिकः बवर्ष सायकैस्तीक्ष्णैस्तथा शक्तिप्रश्वधैः ततोऽधुत्सटः कोपात् कृत्वा नादम् सुभैरवम् पपातासुरसेनायाम् सिंहो देव्या स्ववाहनः कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जघान महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तल्प्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुः शिरसः कृतास्तेन तथा परे पपौ च रुधिरम् कोष्ठादन्येषाम् धुत्केसरा क्षणेन तद्बलम् सर्वम् क्षयम् नीति महात्मनः तेन केसरिणाम् देव्या वाहनेनातिकोऽपि न श्रुत्वा तम् सुरम् देव्या निहितम् धूम्रलोचनम् बलम् च क्षयितम् कृत्सनम् देवी केसरिणा ततः चुकोप दैत्याधिपतिः शुम्भा प्रस्फुरिताधरः आज्ञापयामाश्च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत् गत्वा च स समानीयताम् लघुः केशेष्वाकृष्यवद्भाव यदि वः संशयो युधि तदा शेषायुधैः सर्वैर्सुरैर्विनिहन्यताम् तस्याम् हतायाम् दुष्टायाम् सिंहे च विनिपातिते शीघ्रम् आगम्यताम् बद्ध्वा गृहीत्वा तामथाम्बिकाम् ओम् इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भ निशुम्भ सेनानि धूम्रलोचन वधो नाम षष्ठोऽध्यायः। ओम नमश्चण्डिकायै। अथ सप्तमोऽध्यायः। अथ ध्यानम्। ओम ध्यायेयम् रत्नपीठे शुकल्पठितम् शृण्वतीम् श्यामलाङ्गीम् न्ययिस्ताङ्घ्रीम् सरोजे शशिशकलधराम् वल्लकीम् वादयन्तीम् काल्हाराबद्धमालाम् नियमितविलसच्चोलिकाम् रक्तवस्तराम् मातङ्गीम् शङ्खपात्राम् मधुर्मधुमदाम् चित्रकोद्भासि भालाम्। ओम ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमः चतुरङ्गबलोपेता युयुरभ्युदयतायुधा दद्रशुस्ते ततो देवीम् ईषद्भासाम् व्यवस्थिताम् सिंहस्योपरि शैलेन्द्र शृङ्गे महती काञ्चने ते दृष्ट्वा ताम् समादातमुद्यमम् चक्ररुद्यतः आकृष्ट चापासि धरास्तथान्ये तत्समीपगः तथा कोपम् चकारोच्चैरम्बिका तानरीम् प्रति कोपेन चास्यावदनम् मशीवर्णम् अभूत्तदा भ्रकुटीकुटिलात्तस्या ललाटफलकाद्युतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणः द्विपीच्चरम् परिधाना शुष्कमासाति भैरवा अतिविस्तारवदना जिह्वाललन् भीषणः निमग्ना रक्तनयना नानापूरितदिङ्मुखा सा वेगेनाभिपतिता
घातयन्ति महासुरान् सैन्ये तत्र सुरारीणाम् अभ्यक्षत तद्बलम् पाश्रीग्रहणाङ्कुश ग्राह्योद्घण्टा समन्वितान् समादायैघस्तेन मुखे चिक्षेप वारणान् तथैव योधम् तुर्गै रथम् सारथिनाम् सह निक्षिप्य वक्त्रे दशनैश्चर्व्यन्त्यति भैरवम् एकम् जग्राह केशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि सशस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह रुषा दशनैर्मथितान्यपि बलिनाम् तद्बलम् सर्वम् असुराणाम् दुरात्मनाम् ममर्दा भक्षच्चान्यैन् अन्याश्चातैडे तथा असिना निहताः केचित् खट्वाङ्गताडिताः जगम् उर्विनाशमसुरा दन्ताग्राः विहतास्तथा क्षणेन तद्बलम् सर्वम् असुराणाम् निपातितम् दृष्ट्वा चण्डो अभिद्रुद्राव ताम् कालीमतिभीषणाम् सर्वर्षैर्महाभीमैर्भीमाक्षीम् ताम् महासुरा छादयामाश्चक्रैर्मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्येकानि विस्मानानि तन्मुखम् बभ्रु यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमम् भैरवनादिनी काली कराल वक्त्रान्त्र दुर्दर्श दशनोज्ज्वला उत्थाय च महासीतम् देवी चण्डमधावत् गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डो अभ्यधावत्ताम् दृष्ट्वा चण्डम् निपातितम् तमप्यपादत् भूमौ सा खड्गाभिहतम् रुषा हतशेषम् ततः सैन्यम् दृष्ट्वा चण्डम् निपातितम् मुण्डम् च सुमहावीर्यम् दिशो भेजे भयातुरम् शिरश्चण्डस्य काले च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहास मिश्रमभेत्य प्रचण्डिकाम् मया त्वात्रौ प्रहितो चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्भम् निशुम्भम् च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीम् कल्याणी ललितम् चण्डिकावचः यस्माच्चण्डम् च मुण्डम् च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि ओम् इति श्री मार्कण्डे पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये चण्डमुण्डवधो नाम 7मो अध्याय। ओम नमश्चण्डिकायै। अथष्टमोऽध्यायः। अथ ध्यानम्। ओम अरुणाम् करुणावतारङ्गिताङ्क्षी धित्पाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृताम् मयूखैरमहित्येव विभावये भवानी। ओम ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोऽप्राधीन चेत्तः शुम्भा प्रतापवान् उद्योगम् सर्वसैन्यानाम् दैत्यानामादिदेशसः अद्य सर्वबलैर्दैत्यः खड्गशीतरुदायुधः कम्बूनाम् चतुर्शीतिर्निर्यान्तु स्वबलैर्वृतः कोटिवीर्याणि 50 असुराणाम् कुलानि वै 100 कुलानि धौम्राणाम् निर्गच्छन्तु ममाज्ञाः कालका दौर्हृदा भौर्या कालकेयास्तथासुरः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरितामम् इत्याज्ञाप्य स्वरपतिः शुम्भो भैरवशासनः निर्जगाम् महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तम् चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूर्यामास धरणी गगनान्तरम् ततः सिंहो महानादम् अतीव कृत्वान् घण्टास्वनेन तन्नादम् अम्बिका चोबृहन्यत् धनुर्जा सिंहघण्टानाम् नादा पूर्तिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानन तम् निनादम् उपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारितः एतस्मिन्नन्तरे भूप विनाशाय सुरदुषाम् भवाया नृसिंहानामतिवीर्बलान्वितः
ब्रह्मेश गोविष्णूनां तथेन्द्रस्य च शक्त्याः श्रीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वद्देव हि तच्छक्ति सुरान् योधुमाययो हंसयुक्त विमानाग्रे साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणा शक्तिर्ब्रह्माणी सा विधीयते माहेश्वरी वृषारूढ़ा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरबलवाहना योधुमभयाययो दैत्यानम्बिका गुरुरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शंखचक्रगदा शारंग खड्गहस्ताभ्युपाययो यज्ञवाराहमतलं रूपं या बिभ्रतो हरेः शक्ति साप्ययाययो तत्र वाराहीं बिभ्रति तनुम् नारसिंहीं नरसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्त नक्षत्र संहतिः वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सः तथा परिवृतिस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुरः शीघ्रं मम प्रीत्या अह चण्डिकाम् ततो देवी श्रीरातु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा च धूम्रजटिलम् ईशानमपराजितः दूतत्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभताम् देवाः सन्तु हविर्भुजः यूयम् प्रयात् पातालम् यदि जीवितुमिच्छथ बलाबले पादच्चेद भवन्तो युद्धकाङ्क्षिणः तदा गच्छत् तृप्यन्तु मच्छिवः प्रशितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवा स्वयं शिवदूतीति लोकेऽस्मिन् स्ततः साख्यातिमागतः ते अपि श्रुत्वा वचो देव्या शर्वाख्यतम् महासुरः अमर्षा पूरिता जगमुर् यत्र कात्यायनी स्थितः तथा प्रथम मेवाग्रे शरशक्तिरिष्टिवृष्टिभिः बवर्षुद्धतामर्षास्ताम् देवी ममरारयः सा च तान् प्रहितान् बाणाच्छूलशक्ति प्रश्वधान् चिच्छेद लीलायद्धमात् धनुर्मुक्तैर्महेषुभिः तस्याग्रस्तथा काली शूलपाता विदारितान् खट्वाङ्गयोथितांश्चरीन् कुर्वती व्यच्चरत्तदा कमण्डलू जलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाक्रोच्छत्रून् येन येन समधावतिः माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जङ्घान् कौमारी तथा शक्त्यातिकोपन ऐन्द्रीकुलस्पातेन शतशो दैत्यदानवः पेतुर्विदारतः पृथिव्याम् रुधिरौघ प्रवर्षिणः तुण्डप्रहार विध्वस्ता दंष्टाग्रक्षतवक्षसः वाराहमूर्त्या न्यपन्तश्चक्रेण च विदारितः नखैर्विदातांश्चन्यान् भक्ष्यन्ति महासुरान् नारसिंही चचाराजौ ननादपूर्ण दिगम्बरः चण्डाट्टहासैर्सुरः शिवदूत्यविदूषितः पेतुः पृथिव्याम् पतितांस्तांश्चखादात्तासदः इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दिष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकः पलायन् परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योधुमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत यस्य श्रीरितः समुत्पतति मेदिन्याम् तत्प्रमाणस्तदासुरः युयुधे सा गदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलशे नास्तस्याशु बहुशुस्रावशोणितम् समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमः यावन्ता पतितास्तस्य श्रीरारक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवः समम् मातृभिर्यत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बवाह रक्तम् पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनम् चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतम् सुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुद्धिस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरैः
शक्त्या जगान कौमारे वाराही च तथासिनः माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपात्यो भयरक्तौघ स्तेनासन् शत्सो असुरः तैश्चासुरसिक्सम्भूतैर्सुरैः सकलम् जगत् व्याप्तमासीत् ततो देवा भयमाजमुरुत्तमम् तान् विशृणन्नान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णवदनं कुरु मच्छस्तर्पात् सम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वम् वक्त्रेणानेन वेगिना भक्ष्यन्ति चररणे तदुपन्नान् महासुरान् एवमेष क्षयम् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पतस्यन्ति चापरे इत्युक्त्वा ताम् ततो देवी शूलेनाभिजघान्तम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो असावजघानात् गदया तत्र चण्डिकाम् न चास्या वेदनाम् चक्रे गदापातो अल्पिकामपि तस्याः तस्य देहात्तु बहुसस्रावशोणितम् यतस्ततस्वक्त्रेण चामुण्डा सम्प्रीतच्छति मुखे समुद्गता तेऽस्या रक्तपातान् महासुरः ताश्चखादात् चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसीभिष्टिभिः जघान रक्तबीजम् तम् चामुण्डा पीति शोणितम् स पपात् महीपृष्ठे शस्त्रसंगसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षम् अतुलम् अवापुस्त्रिदशा नृप तेषाम् मातृगणो जातो ननर्ता शृङ्गमदोधतः ओम् इति श्री मार्कण्डे पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये रक्तबीजवधो नाम 8मो अध्यायः। ॐ नमश्चण्डिकायै। अथ 9मोऽध्यायः। अथ ध्यानम्। ॐ बन्धूकाञ्चन्यभम् रुचिराक्षमालाम् पाशाङ्कशौचवर्दाम् निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणम् त्रिनेत्रमर्धाम्बिकेशमनिशम् वपुराक्ष्यामि। ॐ राजा उवाच विचित्रमिदमाख्यातम् भगवन् भवतामहम् देव्याश्चैत्रमाहात्म्यम् रक्तबीजवधाश्रितम् भूयश्चेच्छाम्यहम् श्रोतुम् रक्तबीजे निपातिते चकार शुम्भो यत्करम् निशुम्भश्चातिकोपनः। ऋषिरुवाच चकारकोपमतुलम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हत्येषन्वेषु चाहवे। हन्यमानम् महासैन्यम् विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोवत् मुख्यया सुरसेनया। तस्याग्रस्तस्तथा पृष्ठे पार्श्वोश्च महासुरः सन्दष्टौ स्फुटा क्रुद्धा हन्तु देवीमुपायौ। आजगाम् महावीर्यः शुम्भोऽपि सुबलैर्वितः निहन्तुः चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शर्वर्षम् अतीवोग्रम् मेघयोरिव वर्षतौः। चिच्छेदास्ताच्छास्ताभ्याम् चण्डिका स्वश्रोत्क्रैः ताडयामाश्चाङ्गेषु शस्त्रौघर्सुरेश्वरौ। निशुम्भो निशितम् खड्गम् चर्मचादाय सुप्रभम् अताड्यन्मूर्धनि सिंहम् देव्या वाहनमुत्तमम्। ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेद चर्मचाप्यष्टचन्द्रकम्। छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेप सोऽसुरः तामपश्यद्विधा चक्रे चक्रेणाभिमुखागताम्। कोपाधमातो निशुम्भवत् शूलम् जग्राह दानवः आयातम् मुष्टिपातेन देवी तच्चापि चूर्ण्यत्। आविद्यात् गदाम् सोऽपि चिक्षेप चण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागतः। तथा परशुहस्तम् तमायान्तम् दैत्यपुङ्गवम् आहत्य देवी बाणौघैर्पातयत भूतले। तस्मिन् निपतते भूमौ निशुम्भे भीम विक्रमे भ्रातरयतीव संक्रुद्धा प्रयौ हन्तुमम्बिकाम्।
सारथस्थस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिर्तुल्यैर्व्याप्य शेषाम् भवो नभः तमायन्तम् समालोक्य देवी शङ्खमवादयत् जया शब्दम् चापि धनुश्चकारातीव दुस्सहम् पूरयामास कुकुभो निजघण्टा स्वनेन च समस्तदैत्यसैन्यानाम् तेजोवद्भिदायिना ततः सिंहो महानादैस्त्याज्यते भमहामदैः पूरयामास गगनम् गाम् तथैव दिशो दश ततः काले समुत्पत्य गगनम् क्षमामताडयत् कराभ्याम् तन्निनादेन प्राक्स्वनास्ते तिरोहता अट्टाट्टहासम् शिवम् शिवदूती चकारः तैः शब्दैः सुरास्त्रेषु शुम्भः कोपम् परम् ययौ दुरात्मंस्तिष्ठ तिष्ठेति व्याजहाराम्बिका यदा तदा जेत्तभिहितम् देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणः आयान्ति बहिनर्कूटाभा सा नृस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयन्तरम् निर्घात् निःस्वनो घोरो जितवान् वनीपते शुम्भमुक्ताच्छरान् देवीम् शुम्भस्तत्प्रहित्राञ्छरान् चिच्छेद स्वश्रैरुग्रैः शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघान्तम् सा तदाभिहितो भूमौ मूर्छितो निपपातः ततो निशुम्भा सम्प्राप्य चेतनामात्तकार्मुकः आजघान् शरैर्देवीम् कालीम् केसरणीम् तथा पुनस्कृत्वा बाहूनाम् आयुतम् दनुजेश्वरः चक्र आयुधेन दितिजच्छादयामाश्चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी चिच्छेद तानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत् वै हन्तुम् दैत्यसेनाम् समावृतः तस्यापतत् एवाशु गदाम् चिच्छेद चण्डिका खड्गेन सिद्धारेण स च शूलम् समाददे शूलहस्तम् समायन्तम् निशुम्भ ममरार्दनम् हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृद्यान्निः श्रितोऽपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनुवत्ततः शिरिश्चिच्छेद खड्गेन ततो असावत् तद्भुवि तथा सिंहश्चखादोग्रम् दंष्टुक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शक्ति निर्भिन्नः केचिन्नेषुर्महासुरः ब्रह्माणि मन्त्रपूतेन तोयनान्येन निराकृतः माहेश्वरी त्रिशूलेन भिन्नः पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डम् खण्डम् च चक्रेण वैष्णव्या दानवः कृतः वज्रेण चेन्द्रियहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुरः केचिन्नष्टः महाहवात् भक्षिताश्चापरे काले शिवदूती मृगाधिपैः ओम् इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे दैवी महात्म्ये निशुम्भवधो नाम नवमो अध्यायः। ओम नमश्चण्डिकायै अथ दशमोऽध्यायः। अथ ध्यानम्। ओम उत्तप्त हेमरुचिराम् रविचन्द्रवहनी नेत्राम् धनुषशरयुताङ्कुश पाशशूलम् रम्यैर्भुजैश्च दधतीम् शिवशक्तिरूपाम् कामेश्वरीम् हृदि भिजामि धृतेन्दुलेखाम्। ओम ऋषिरुवाच निशुम्भम् निहतम् दृष्ट्वा भ्रात्रम् प्राणसंमितम् हन्यमानम् बलम् चैव शुम्भा क्रुद्धोऽब्रवीद्वचा बलावले पादुष्टे त्वम् मा दुर्गे गर्भमावह अन्यासम् बलमाश्रित्य युध्यसे याति मानिनि। देव्योवाच एकैवाहम् जगत् यत्र द्वितीय काममापरा पश्यैता दुष्टम्यैव विशन्त्यो मद्विभूत्याः। तथा समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनो जग्मुर् एकैवासी तदाम्बिका। देव्योवाच अहम् विभूत्या बहुभिरः रूपैर्यदा स्थितः तम् संहृतम् यैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रवृत्ते युद्धम्
देव्याः शुम्भस्य चोभयोः पश्यताम् सर्वदेवानाम् असुराणाम् च दारुणम् शर्वर्षैः जितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युग्मभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्स्त्राणि शत्सो मुमुचे यान्यथाम्बिका भवञ्जितानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरि बभञ्जलील्यैवोग्रोः हुङ्कारोच्चारणादिभिः तथा शर्षतैर्देवीम् आच्छादयत् सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदिचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम् तथा खड्गमुपादाय शतचन्द्रम् च भानुमत् अभ्यधावत् तदा देवीम् दैत्यानामधिपेश्वरः तस्या पतत् एवाशु खड्गम् चिच्छेद चण्डिकः धनुर्मुक्तैः शितैर्बाणैश्चरम् चार्ककरामलम् हताश्वः सा तदा दैत्यश्छिन्न धन्वा विसारथिः जग्राहमुद्गरम् घोरम् अम्बिका निधनोद्यतः चिच्छेदा पततस्तस्य मुद्गरम् निश्चैश्रैः तथापि सो अभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् सा मुष्टिम् पातयामास हृदये दैत्यपुङ्गवः देव्यास्तम् चापि सा देवी तेलनोरसताडयात् तलप्रहाराभिहतो निपपात्महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीम् गगनमास्थितः तत्रापि स निराधारा युधे तेन चण्डिका नियुद्धम् खे तदा दैत्यश्चण्डिका च परस्परम् चक्रतुः प्रथमम् सिद्ध मुनि विस्मयकारकम् ततो नियुद्धम् सुचिरम् कृत्वा नेताम्बिका सह उत्पात्य भ्रामयामास चिक्षेप धरणीतले साक्षिप्तो धरणीम् प्राप्य मुष्टिम् उद्यम्य वेगितः अभ्यधावत् दुष्टात्मा चण्डिका निधिनेच्छया तमास्यान्तम् ततो देवी सर्वदैत्यजनेश्वरम् जगत्याम् पातयामास भित्त्वा शूलेन वक्षसि सागतासुः पपातोरव्याम् देवी शूलाग्रविक्षतः चालयन् सकलाम् पृथ्वीम् सावधिद्वीपाम् सपर्वताम् ततः प्रसन्नमखिलम् हते तस्मिन् दुरात्मनि जगत्स्वास्तमतीवा निर्मलम् चाभवन्नभः उत्पात मेघा शोल्का ये प्रागासंस्ते शमम् ययुः सरितो मार्गवाह्यंस्त तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहिते तस्मिन् गन्धर्वा ललितम् जुगुः आवाद्यंस्तथैवान्यै नन्दितुश्चाप्सरोगणाः बभूव पुण्यास्तथा वार्ता सुप्रभो अभूव दिवाकरः जज्ज्वल्लुश्चागन्यः शान्तः शान्तः दिग्जनित्स्वनः ओम् इति श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भवधो नाम 10मो अध्यायः। ॐ नमश्चण्डिकायै। अथ एकादशोऽध्यायः। अथ ध्यानम्। ॐ बालरविद्युतिम् इन्दुकिरीटाम् तुङ्गुकुचाम् नयनत्रययुक्ताम् समेरमुखी वरदाङ्कुशपाशाभीतिकराम् प्रभजे भुवनेशी। ॐ ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्रः सुरा वह्निः पुरोगमास्ताम् कात्यायनी तुष्टुवुरिष्टलाभाद् विकाशि वक्त्रा विकाशिताशः। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतो अखिलस्य। प्रसीद विश्वेश्वरी पाहि विश्वम् तमीश्वरी देवी चराचरस्य। आधारभूता जगतस्त्वमेका मही स्वरूपेण यतः स्थितासि। अपां स्वरूपस्थितया त्वयैतत्ताप्यायते कृत्सनमलङ्घवीर्ये। त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजम् परमासि माया। सम्मोहितम् देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। विद्याः समस्तास्तव देवी भेदाः स्त्रियः समस्ताः सकला जगत्सु। त्वय्येकया पूरितम् व्ययितत् का ते स्तुतिः स्तव्यपरा परोक्तिः।
सर्वभूता यदा देवी स्वर्गमुक्ति प्रदायिनी त्वां स्तुता स्तुतयेका वा भवन्तु परमोक्तयाः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते कलाकाष्ठादिरूपेण परिणाम प्रदायिनी विश्वस्यौ परतौ शक्ते नारायणी नमोस्तुते सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सृष्टि स्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते हंसयुक्त विमानस्थे ब्रह्माणी रूपधारिणी कौशंभा क्षरिके देवी नारायणी नमोस्तुते त्रिशूल चंद्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूर कुक्कुटवृते महाशक्तिधरे अनघे कौमारी रूप संस्थाने नारायणी नमोस्तुते शंख चक्र गदाशारन गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते गृहीतोग्र महाचक्रे दंष्ट्रो धृत वसुंधरे वराह रूपिणी शिवे नारायणी नमोस्तुते नृसिंह रूपेण उग्रेण हंतुम दैत्यान् कृतोद्यमे त्रैलोकत्राण सहिते नारायणी नमोस्तुते किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वृत्र प्राण हरे चैन्द्री नारायणी नमोस्तुते शिवदूती स्वरूपेण हत दैत्य महाबले घोर रूपे महारावे नारायणी नमोस्तुते दंष्ट्राक्रालवदने शिरोमाला विभूषणे चामुंडे मुंडमथने नारायणी नमोस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि स्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते मेघे सरस्वती वरे भृत्ति वाभ्रवी तामसी नियते त्वं प्रसीदेशे नारायणी नमोस्तुते सर्व स्वरूपे सर्वेशे सर्वशक्ति समन्विते भय भयस्त्राहिनो देवी दुर्गे देवी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनी नमोस्तुते ज्वालाक्रालमत्युग्रं शेषासूरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोस्तुते हिनस्ति दैत्यतेजांसि स्वनेना पूरया जगत् सघंटा पातु नो देवी पापेभ्यो अनः सुतानि असुरा श्रीवसा पंकचित्तस्ते करोज्ज्वलः शुभाय खड्गो भवतु चंडिके त्वां नता भयम् रोगान् शेषान् अपहंसि तुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामिश्रितानां न विपन्नराणां त्वामिश्रिता ये श्रयतां प्रयान्ति एतत् कृतं यत् कदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैर्नेकैर्बहुधा तमूर्तिं कृताम्बिके तत्प्रकृति कान्या विद्यासु शास्त्रेषु विवेक दीपेष्वादेषु वाक्येषु चाकात्वदन्या मम त्वगर्तेति महान्धकारे बिभ्रामि यत्ते तदतीव विश्वम् रक्षांसि यत्रोग्र विशाश्च नागा यत्तारयो दस्यु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरी त्वं परिपासि विश्वम् विश्वात्मिका धारयसीति विश्वम् विश्वेश बन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्ति नम्रः देवी प्रसीद परिपालयनोर्भीतेर् नित्यं यथा सुरवधा दधुनैव सद्यः पापानि सर्वजगतां प्रश्नं नयाशु उत्पात पाक जनतास् महोपसर्गान् प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनां मीड्ये लोकानां वरदा भव देव्योवाच वरदाहं सुरगणा वरं यन्मन् सेच्छथ तं वृणुध्वं प्रयच्छामि जगतामुपकारकम् देवावचुः सर्वावधा प्रशमनं त्रैलोकस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैर्विनाशनम् देव्योवाच वैवस्वते यन्त्रे प्राप्ते 28 युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्यते महासुरौ
नन्दगोप गृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाश्यैष्यामि विन्ध्याचल निवासिनि पुनरप्यति रौद्रेण रूपेण पृथ्वीतले अवतीर्हनिष्यामि वैप्रचित्तांस्तु दानवान् भक्ष्यन्ताश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्यवहारिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्याम् अनावृष्ट्यामनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययोनिजा ततः शतेन नेत्राणाम् निरीक्षिष्यामि यं मुनीन् कीर्तिष्यन्ति मनुजः शताक्षीमिति मा ततः ततोऽहमखिलं लोकमात्म देशमुद्भवैः भरिष्यामि सुरः शाकैरावृष्टैः प्राणधारकैः शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरम् दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भविष्यामि मुनीनां त्राणकारणात् तदा मां मुनिः सर्वे स्तोष्यन्त्या नम्रमूर्त्या भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यास्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा असङ्ख्येष्टपदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरम् भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं कृष्याम्यरिसंक्षयम् ओम इति श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये देव्याः स्तुतिर्नाम एकादशो अध्याय। ओम नमश्चण्डिकायै अथ द्वादशो अध्याय। अथ ध्यानम्। ओम विद्युद्दामः समप्रभाम् मृगपतिस्कन्धस्थिताम् भीषणाम् कन्याभिः करवालखेटबिलसद्धस्ताभिरासेविताम् हस्तैश्चक्रगदाशिखेट विशिखांश्चापम् गुणम् तर्जनीम् बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे। ओम देव्योवाच एभिः स्तवैश्च मानित्यम् स्तोष्यते यः समाहिता तस्याहं सकलां बाधां नाशिष्याम्यस्य संशयम् मधुकैटभनाशं च महिषासुरघातनं कीर्तिष्यन्ति ये तद्वद् बधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैवे भक्त्या मम महात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थान चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम् शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शस्त्रान् लतो योधात् कदाचित् संभविष्यति तस्मान् ममैतन्महात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्यैनं हि तत् उपसर्गान् शेषांस्तु महामारी समुद्भवान् तथा त्रिभिद्मुत्पातं महात्म्यं शमयेनमम् यत्रैतत् पठ्यते सम्यक् नित्यमायतनेमम् सदा न तद्विमोक्ष्यामि साम्निध्यं तत्र मे स्थितम् बलिप्रदाने पूजायाम् अग्निकारे महोत्सवे सर्वं ममैतच्चरितम् उच्चारिं श्राव्यमेव च जानता अजानता वापि बलिपूजां तथा कृताम् प्रीतच्छिष्याम्यहं प्रीत्या वहनि होमं तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्महात्म्यं श्रुत्वा भक्ति समन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्महात्म्यं तथा चोपपत्त्यः शुभः पराक्रमं च युद्धेषु जायते निर्भय पुमा रिपुवः संख्यं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां महात्म्यमं शृण्वताम् शान्ति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने
ग्रहपीडासु चोग्रासु महात्म्यं शृणुयानमम् उपसर्गः शमं यान्ति ग्रहपीडाश्च दारुणः दुःस्वप्नं च निर्भिर्दृष्टं सुस्वप्नुपजायते बालगृहाभिभूतानां बालानां शान्तिकारकं संघातभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षोभूत्पिशाचानां पठनादेव नाशनम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्धधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्ष्णीयैर्हर्निशम् अन्यैर्विविधैर्भोगैः प्रदानैर्वत्सरेण्यः प्रीतिर्मे क्रियते सास्मिन् सुकृत्सुचरिते श्रुते श्रुतं हरति पापानि तथा आरोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरीकृतं भयं पुंसां न जायते युष्माभिस्तुत्यो याश्च ब्रह्मऋषिभिः कृतः ब्रह्मणा च कृतास्तास्तु पृच्छन्ति शुभां मतिम् अरण्ये प्रान्ते वापि दावाग्निपरिवारतः दस्युभिर्वा शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो बध्यो बन्धगतोऽपि वा आघूर्णितो वा पातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु संग्रामे भृशदारुणे सर्वबाधासु घोरासु वेधा नाभ्यर्थितोऽपि वा समरणमैतच्चरितं नरो मुच्येत संकटात् मम प्रभातात् सिंहाद्या दस्यवो वैणस्तथा दूरादे प्लायन्ते समर्थश्चरितं मम ऋषिरुवाच इत्युक्ता स भगवती चण्डिका चण्डविक्रमा पश्येतामेव देवानां तत्रैवान्तर्धीयत ते अपि देवा निरान्तका स्वाधिकारान् यथा पुरा यज्ञभागभुजा सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भो देवृपो युधि जगद्विध्वंसिनी तस्मिन् महोग्रे अतुल विक्रमे निशुम्भेच महावीर्ये शेषः पतालमाययुः एवं भगवती देवी स नित्यापि पुनः पुनः सम्भूय कुरुते भू जगतः परिपालनम् त्यैतन्मोह्यते विश्वं सै विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा रिद्धिं प्रयच्छति व्याप्तं त्यैतत् सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टि भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा ग्रहे सैव भावे तया लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिधर्मे गतिं शुभाम् ओम इति श्री मार्कण्डे पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये फलस्तुतिर्नाम 12 अध्यायः। ओम नमश्चण्डिकायै। अथ 13 अध्यायः। अथ ध्यानम्। ओम बालार्कमण्डलां भासां चतुर्बाहु त्रिलोचनां पाशाङ्कुशबलाभीतिर्धारयन्तीं शिवां भजे। ओम ऋषिरुवाच एतत्ते कथितं भूप देवी महात्मुत्तमम् एवं प्रभावा स देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव निरणां भोग स्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथा स नराधिपः प्राणिपत्य महाभागम् तं ऋषिं संसितव्रतम्
निर्विण्णो अति ममत्वेन राज्या अपहरणेन च जगाम सद्यस्तपसे सच वैश्यो महामुनि संदर्शनार्थं वाया नदी पुलन संस्थिता साच वैश्यस्तपस्तेपे देवी सूक्तं परम जपन् तौ तस्मिन् पुलने देव्यः कृत्वा मूर्ति महिमयम् अर्हणां चक्रुतुष्टस्य पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगात्रा श्रीकुक्षितम् एवं समाराध्यतो स्त्रीभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्योवाच यत् प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मतस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्डेयोवाच ततो वत्रे नृपो राज्यं बिभ्रंशन्य जन्मनि अत्रैव च निजं राज्यं हतशत्रु बलं बलात् स्वपि वैश्यस्ततो ज्ञानं बभ्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः संगविच्युतिकारकम् देव्योवाच स्वल्पैर्होर्भिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपुंस्खलितं तव तत्र भविष्यति मृतश्च भूया सम्प्राप्य जलं देवाद्व्यवस्यतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवरी त्वया यश्च वरो असमत्तो अभिवाञ्छितः तं पृच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति मार्कण्डेयोवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरम् बभूवान् तर्हिता सद्यो भक्त्या तभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथा क्षत्रियर्षवः सूर्याज्जनं समासाद्य सावर्णिर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरथा क्षत्रियर्षवः सूर्याज्जनं समासाद्य सावर्णिर्भविता मनुः क्लीं ओम इति श्री मार्कण्डे पुराणे सावर्णिके मन्वन्त्रे देवी महात्म्ये सुरत वैश्योर्वरप्रदानं नाम त्रयोदशोऽध्यायः।